लक्ष्मीन्द्रसिंह तव पाद सरोज युग्म ब्रह्मेन्द्र रुद्र मुनिपुंगव शिरोभिवन्द्ये श्रीमच्छटार्यतिराज सुपूजिते च नित्यं मदीय हृदय दृढ़मस्तु लग्नम् सभायै नमः। अस्मद्गुरुपरम्परायै नमः। अद्य श्रीभाष्ये तृतीयम् अधिकरणं वयं पश्यामः। अस्मिन् अधिकरणे इदं सूत्रं शास्त्रयोनित्वात् इति चतुसूत्र्यां तृतीयं सूत्रमिदं सूत्रम्। चतुसूत्र्यां चत्वारि सूत्राणि सन्ति इति पूर्वमेव उक्तम्। चतुर्णां सूत्राणां मिलित्वा चतुसूत्री इति नामकथनमपि अस्ति। अत्र ब्रह्मविचारः न आरम्भणीयः इति प्रतिपादनं कृतं पूर्वपक्षिभिः जिज्ञासाधिकरणे। कुतः इत्युक्तौ ब्रह्म सिद्धवस्तु इति उक्त्वा सिद्धवस्तूनां प्रामाण्यं नास्ति। पुनः सिद्धवस्तूनां पुनः कथनेन प्रामाण्यं न लभ्यते। सिद्धवस्तु उपनिषदः न वदन्ति। उपनिषदः सर्वदा कार्यवस्तुनः विषये एव वदन्ति इति उक्तम्। उपनिषदः अर्थवादत्वात् इत्यपि सूचितम्। परिनिष्पन्ने वस्तुनि पुनः अर्थ असंभवात्, नूतन अर्थ असंभवात् ब्रह्मणः उपनिषदा प्रामाण्य निरूपणेन प्रयोजनं नास्ति इत्यतः ब्रह्मविचारः नैव आरम्भणीयः इति प्रतिपादितम्। तत्र अथातो ब्रह्मजिज्ञासा इत्यत्र जिज्ञासाधिकरणे जिज्ञासाधिकरण रचना इत्यस्मिन् भागे एतत् सर्वं श्रीभाष्यकारैः तत्र प्रतिपादितम् अस्ति। अनन्तरं जन्माद्यधिकरणं, जन्माद्यधिकरणे लक्षणम् उक्तम्। सृष्टिस्थितिप्रलय कर्ता परमात्मा इति प्रतिपादितम्। जन्मादयः विशेषणत्वेन उपलक्षणत्वेन च ब्रह्म लक्षयन्ति इति प्रतिपादितम्। अनन्तरम् अधिकरणं शास्त्रीयोनित्वाधिकरणम्। इदं तृतीयम् अधिकरणम्। अस्मिन् अधिकरणे ब्रह्मणः ब्रह्मविषये प्रमाणम् उच्यते। पूर्वमेव मया उक्तमासीत् लक्षणप्रमाणाभ्यां हि वस्तुसिद्धिः इति। एकस्य वस्तुनः सिद्ध्यर्थं लक्षणं वक्तव्यमस्ति, प्रमाणञ्च प्रदर्शनीयमस्ति। लक्षणं तु द्वितीयाधिकरणे उक्तं। यतो वा इमानि भूतानि जायन्ते इति तत्र विषयवाक्यमासीत्। अस्मिन् अधिकरणे प्रमाणं किम् इति निरूप्यते। प्रत्यक्षप्रमाणेन ईश्वरः न सिद्ध्यति इत्युच्यते। प्रथमं केन प्रमाणेन ईश्वरं निरूपयितुं शक्नुमः इति चेत् तत्र उच्यते न प्रत्यक्षप्रमाणेन। प्रत्यक्षप्रमाणेन ईश्वरं निरूपयितुं न शक्नुमः इत्यत्र तावान् विवादः नास्ति। यद्यपि प्रत्यक्षप्रमाणेन न सिद्ध्यति ईश्वरः, तथापि अनुमानप्रमाणेन सिद्ध्यति खलु
इति तत्र सन्देहः जायते। प्रमाणं तु त्रिविधं, प्रत्यक्षम्, अनुमानं, शब्दः इति। ब्रह्मणः अस्मिन् अधिकरणे ब्रह्मणः शास्त्रैकसमधिगम्यत्वम् उच्यते। शास्त्रैकसमधिगम्यः परमात्मा इति शास्त्रवेद्यत्वं ब्रह्मणः अत्र उच्यते। ईश्वरः कथं सिद्ध्यति? शास्त्रप्रमाणेनैव सिद्ध्यति इत्युच्यते। कुतः शास्त्रप्रमाणेन सिद्ध्यति इति वक्तव्यम्? एवमेव वक्तव्यं खलु इति पृष्टे प्रत्यक्षप्रमाणेन न सिद्ध्यति। प्रत्यक्षप्रमाणेन न सिद्ध्यति चेत् अनुमानप्रमाणेन सिद्ध्यति खलु। अस्माभिः स्पष्टं प्रतिपादितमस्ति, क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् इति अस्माभिः स्पष्टं प्रतिपादितम्। ईश्वर अनुमान घट्टे सर्वमपि प्रतिपादितम्। एवं स्थिते शास्त्रिकसमधिगम्यत्वं कथं सम्भवति इति प्रश्नम् आधारीकृत्य शास्त्रोनित्वादिकरणे पूर्वपक्षः उत्थितः। समाधानं श्रीभाष्यकारैः अस्मिन् अधिकरणे सम्पूर्णतया क्रियते। अनुमानानां बहूनि अनुमानानि उच्यन्ते पूर्वपक्षिभिः। सर्वेषाम् अनुमानानां खण्डनमपि क्रियते अत्र श्रीभाष्यकारैः। एवमेव अस्मिन्नेव अधिकरणे केषुचित् स्थलेषु अद्वैतिनः खण्डनमपि अस्ति। एवम् आदौ मीमांसकाः स्वाभिप्रायं वदन्ति, पश्चात् नैयायिकाः अत्र प्रवर्तन्ते। सिद्धान्तस्य आरम्भे किञ्चित् अद्वैतिनः प्रश्नः अपि अस्ति। तत्सर्वं खण्डयन्ति श्रीभाष्यकाराः अस्मिन् शास्त्रीयनित्वाधिकरणे। अत्र अद्वैतिनः खण्डनं तावत् नास्ति। अग्रिमम् अधिकरणम् अस्ति समन्वयाधिकरणम् इति। तत्रैव पूर्वपक्षखण्डनम् अधिकतया दृश्यते अद्वैतिनः विषये। तत्र द्वौ वादी स्तः, ध्याननियोगवादी इति कश्चन, निष्प्रपञ्चनियोगवादी इति कश्चन। इत्येवं रूपेण तत्र अधिकरणविचाराः वर्तन्ते। प्रकरणम् अनुसरामः। प्रकरणं तावत् शास्त्रीयोनित्वाधिकरणं। शास्त्रीयोनित्वात् इति एकं सूत्रम् अत्र अस्ति। जगज्जन्मादिकारणं ब्रह्म वेदान्तवेद्यम् इत्युक्तम्। तदयुक्तं तद्दिन वाक्यप्रतिपाद्यम्। अनुमानेन सिद्धिः अनुमानेन सिद्धः इति आशङ्क्याः शास्त्रीयोनित्वात् इति। जगज्जन्मादिकारणं ब्रह्म वेदान्तवेद्यम्। यतो वा इमानि भूतानि जायन्ते इति तत्र विषयवाक्यं पूर्वस्मिन् अधिकरणे। तस्य वाक्यस्य को अर्थः? यतो वा इमानि भूतानि जायन्ते इति जन्म, येन जातानि जीवन्ति इति स्थितिः, यत् प्रयन्ति अभिसंविशन्ति इति लयः। एवं क्रमेण जगज्जन्मादिकारणं जगतः सृष्टिस्थितिप्रलयानां कारणमस्ति परमात्मा इति तत्र प्रतिपादितम्। तत् कथं ज्ञायते इत्युक्तौ वेदान्तवेद्यम् इत्युक्तम्। वेदान्तवेद्यं वेदान्तेन ज्ञातव्यमस्ति। जगज्जन्मादिकारणं ब्रह्म इति वेदान्तैः प्रतिपाद्यम्। यतो वा इमानि भूतानि जायन्ते इति वाक्यजातं ब्रह्मणः जगज्जन्मादिकारणत्वम् इति तत्र प्रतिपाद्यम्।
तदयुक्तम् इति पूर्वपक्षिणः आशयः। यद्भवद्भिः उक्तं वेदान्तवेद्यं जगज्जन्मादिकारणं ब्रह्म इति तदयुक्तम् तद्दिन वाक्यप्रतिपाद्यम्। कुतः तदयुक्तम् इत्युच्यते? भवद्भिः वाक्यप्रतिपाद्यम् इत्युक्तं वेदान्तवेद्यम् इत्युक्तम्, अतः तत् खण्ड्यते अस्माभिः। स्पष्टम् अस्माभिः सिद्धान्तिभिः स्पष्टं प्रतिपादितं पूर्वस्मिन् अधिकरणे। तस्य खण्डनरूपेण पूर्वपक्षः उत्थितः इत्युक्तौ तत्र बलमपेक्षते खलु। बलं किमस्ति इत्युक्तौ शास्त्रस्य अपेक्षया शास्त्रेणैव ज्ञातव्यम् इति स्पष्टं प्रतिपादितं। पूर्वपक्षिणः अभिप्रायः कः? शास्त्रस्य अपेक्षया अन्यत् प्रमाणमस्ति, अप्राप्ते हि शास्त्रम् अर्थवत् इति एकः न्यायः। प्रमाणान्तरैः अवेद्यं यदस्ति तत् शास्त्रेण वेद्यम् इति वक्तव्यमस्ति। अवगम्यते वा? प्रमाणान्तरैः प्रत्यक्षप्रमाणेन वा अनुमानप्रमाणेन वा यद्वस्तु न ज्ञायते इति स्पष्टं प्रतिपादितं तस्य वस्तुनः विषये शास्त्रस्य प्रवृत्तिरपेक्षते। यदि प्रत्यक्षेणापि ज्ञायते अनुमानेनापि ज्ञायते शास्त्रेणापि ज्ञायते इति भवद्भिः उच्यते, तर्हि शास्त्रस्य प्राधान्यं न सिद्ध्यति। शास्त्रस्य अर्थवत् अर्थवत्वं नाम प्रयोजनवत्वं, शास्त्रस्य प्रयोजनवत्वं न सिद्ध्यति। अतः शास्त्रस्य अपेक्षया अनुमानेन सिद्ध्यते। किं सिद्ध्यति? जगज्जन्मादि कारणम् अथवा जगतः कारणं परमात्मा। जन्मादि कारणम् इति मास्तु, जगतः कारणं परमात्मा इति सिद्ध्यति। कथं सिद्ध्यति? अनुमानेनैव सिद्ध्यति। क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् इति अनुमानेन सिद्ध्यति। तत्र स्पष्टं नैयायिकैः अत्र अ, सम्यक् उच्यते। पूर्वपक्षः बहु सम्यक् भवति। क्वचित् दीपिकायां परिचयः अथवा मुक्तावल्यां परिचयः अस्ति चेत् सम्यक् अवगम्यते अ, अयम् अंशः। तस्दित्याग शास्त्रोनित्वात् तत् आशङ्क्याः तस्य खण्डनं भवति अ, शास्त्रोनित्वात् इति। शास्त्रं यस्य योनिः श्रीभाष्यकाराणां शैली इति पूर्वस्मिन्नेव अधिकरणे प्रतिपादितं। प्रथमं सूत्रार्थः। सूत्रमुक्त्वा सूत्रार्थः वर्ण्यते तैः। शास्त्रं यस्य योनिः तत् कारणं प्रमाणं शास्त्रयोनिः, तस्य भावः शास्त्रयोनित्वं। तस्मात् शास्त्रयोनित्वात् योनिशब्दस्य कारणमित्यर्थः। अयं समासः अपि बहुव्रीहि समासः। पूर्वस्मिन् अधिकरणे बहुव्रीहिः इति तैरेव स्पष्टं प्रतिपादितम्। अत्र शास्त्रं यस्य योनिः तत् कारणं प्रमाणम् इति शास्त्रयोनिः, तस्य भावः शास्त्रयोनित्वं। शास्त्रं योनिः, शास्त्रमेव शास्त्रं यस्य योनिः यं परमात्मानं निरूपयितुं शास्त्रस्यैव अवकाशः इत्यर्थः। शास्त्रस्यैव अवकाशः, अन्येषाम् अवकाशः नास्ति इत्यर्थः। अन्येषां नाम प्रत्यक्षस्य वा अनुमानस्य वा अथवा उपमानस्य, नो चेत् अर्थापत्तेः अनुपलब्धेश्च एवं यस्य कस्यापि प्रमाणस्य भगवतः निरूपणं तु न सम्भवति इत्यर्थः। अतः शास्त्रं यस्य योनिः तत् कारणं प्रमाणं शास्त्रयोनिः, तस्य भावः शास्त्रयोनित्वं। तस्मात् शास्त्रयोनित्वात्, तस्मात् ब्रह्मज्ञानकारणत्वात् शास्त्रस्य तद्योनित्वं ब्रह्मणः। ब्रह्मज्ञानकारणत्वात् ब्रह्म शास्त्रप्रमाणेनैव ज्ञातुं शक्यते, अतः तद्योनित्वम्।
अत्यंत अतीन्द्रियत्वेन प्रत्यक्षादि प्रमाण अविषयतया ब्रह्मणः शास्त्रैक प्रमाणकत्वात् उक्त स्वरूपं ब्रह्म यतो वायुमानि भूतानि जायन्ते इत्यादि वाक्यं बोधयत्येव इत्यर्थः। अत्यंत अतीन्द्रियत्वेन पश्चात् भाष्ये भविष्यति इदं वाक्यं अतीन्द्रियार्थ विषयं हि श्रुतिः वदति। इंद्रियार्थ विषयं श्रुतिः न वदति। तत्प्रत्यक्षेणैव ज्ञातुं शक्यते। अयं घटः चक्षुरिन्द्रियजन्य चक्षुरिन्द्रियविषयकजन्य प्रत्यक्षेण अस्माभिः ज्ञातुं शक्यते। अतः अतीन्द्रियार्थ विषयं हि श्रुतिः वदति। अमुमपि विषय इदमपि विषयम् अत्यंत अतीन्द्रियत्वेन प्रत्यक्षादि प्रमाण अविषयमस्ति। अतः प्रत्यक्षादि प्रमाण अविषयत्वात् ब्रह्मणः ब्रह्म विषये केन प्रमाणेन ज्ञातव्यमस्ति? ब्रह्मणः ब्रह्मणः विषये शास्त्र प्रमाणेनैव ज्ञातव्यमस्ति। अतः ब्रह्मणः शास्त्रैक प्रमाणकत्वात् शास्त्रं त्यक्त्वा अन्येन प्रमाणेन ज्ञातुं न शक्यते इत्यतः तत्र एवकारः प्रयुक्तः शास्त्रैक प्रमाणकत्वात् इति। शास्त्रम् एकमेव तत्र प्रमाणं भवति। अतः शास्त्रैक प्रमाणकत्वात् उक्तस्वरूपं ब्रह्म उक्तं स्वरूपं ब्रह्म। किम् उक्तं पूर्वं? यतो वा इमानि भूतानि जायन्ते इति जगज्जन्मादिकारणं ब्रह्म इति जगज्जन्मादिकारणं ब्रह्म इति वेदांत वेद्यम् इत्यादि वाक्यं बोधयत्येव। पूर्वं यद्वाक्यम् उक्तं तद्वाक्यम् अमुं विषयं बोधयति इति स्पष्टं ज्ञायते। अवगतं खलु एतावत्पर्यन्तम्? एवम्। आम्। तदुपरि प्रश्नः। ननु शास्त्रयोनित्वं ब्रह्मणः न सम्भवति। प्रमाणान्तरवेद्यत्वात् ब्रह्मणः अप्राप्ते तु शास्त्रम् अर्थवत्। शास्त्रयोनित्वं ब्रह्मणः न सम्भवति। अत्र प्रश्नः नैयायिकानाम् अभिप्रायः। शास्त्रयोनित्वं किमर्थं वक्तव्यं? नैव वक्तव्यमस्ति। अतः शास्त्रयोनित्वं ब्रह्मणः न सम्भवति। मया उक्तं खलु आम्। प्रमाणान्तरवेद्यत्वात् ब्रह्मणः अन्यैः प्रमाणैः वेद्यं ब्रह्म इत्यतः शास्त्रवेद्यत्वं किमर्थम्? एवं किमर्थम् उच्यते? भवतु नाम अन्यैः प्रमाणान्तरैः वेद्यं ब्रह्म इति भवतु। शास्त्रेणापि वेद्यम् इत्यपि वक्तुं शक्नुमः खलु। भवद्भिः एवम् उच्यताम् अनुमानप्रमाणेन ब्रह्म वेद्यम् इति भवद्भिः उच्यतां नैयायिकैः। अस्माभिः आम्। वेदान्तिभिः स्पष्टं प्रतिपाद्यते शास्त्रप्रमाणकत्वं शास्त्रं प्रतिपाद्यते। तत्र कः आम्। क्लेशः? भवता एवम्। भवन्तः भवन्तः भवतां सौकर्यानुगुणं अनुमानेन वेद्यम् इति उच्यतां नाम हम्म। अस्माभिः अस्माकं सौकर्यानुगुणं शास्त्रप्रमाणकत्वम् उच्यते। तत्र भवतां कः क्लेशः इति चेत् न तथा भवद्भिः वक्तुं न शक्यते। प्रमाणान्तरवेद्यत्वात् ब्रह्मणः इति किमर्थम् उक्तम्? अयं न्यायः वर्तते। अप्राप्ते तु शास्त्रम् अर्थवत् इति न्यायः अस्ति। एवम्। शास्त्रस्य अर्थवत्वं कदा कदा सिद्ध्यति? अर्थवत्वं नाम प्रयोजनवत्वं। हम्म। शास्त्रस्य अर्थवत्वं कदा सिद्ध्यति? अन्येन प्रमाणेन अप्राप्ते हम्म। शास्त्रं प्रयोजनवत् भवति एवम्। इति न्यायः सर्वैः अङ्गीकृतः। एवम्। अनुमानप्रमाणेनापि सिद्ध्यति शास्त्रप्रमाणेनापि सिद्ध्यति इत्युक्तौ शास्त्रस्य वैशिष्ट्य कथनार्थम् अप्राप्ते तु शास्त्रम् अर्थवती इति उक्तं खलु। तस्य को लाभः? एवम्। अतः अप्राप्ते तु शास्त्रम् अर्थवत्।
प्रमाणान्तरैः अवेद्यं यदस्ति, प्रमाणान्तरैः अप्राप्तं यदस्ति, प्रत्यक्षप्रमाणेन वा अनुमानप्रमाणेन वा अप्राप्तं यदस्ति, तत्र शास्त्रस्य प्रयोजनवत्वम् अस्ति। तत्कथने शास्त्रस्य प्रयोजनवत्वं वर्तते। एवं। किं तर्हि तत्र प्रमाणम्? तर्हि मीमांसकानाम् अयम् आशयः। हाँ। किं प्रमाणमस्ति वा? शास्त्रं त्यक्त्वा अन्यत् प्रमाणं वर्तते वा? प्रमाणमेव नास्ति खलु। ईश्वरं साधयितुं प्रमाणमस्ति वा इति प्रश्नः। प्रमाणमेव हाँ। नास्ति इति चेत् अ, सर्वेषां प्रमाणानाम् अङ्गीकरणं नास्ति इत्यर्थः। नास्ति अच्छा। इति न अर्थः। ओके। ईश्वरं साधयितुं प्रमाणम् अस्ति उत न? किं तर्हि तत्र प्रमाणं? न तावत् प्रत्यक्षम्। ओहो, प्रमाणमिति चेत् किम्? प्रत्यक्षम् अनुमानं शब्दः इति प्रमाणत्रयम्। एवं। न तावत् प्रत्यक्षम्। प्रत्यक्ष प्रत्यक्षेण ईश्वरः निरूपयितुं न शक्यते। ईश्वरं निरूपयितुं न शक्यते। न तावत् प्रत्यक्षम्। किमर्थं? प्रत्यक्षेण कथम् ईश्वरं साधयितुं न शक्नुमः इत्युच्यते? ओहो, लोके प्रत्यक्षं द्विविधम्। इन्द्रियसम्भवं योगसम्भवं चेति। प्रत्यक्षं तावत् इन्द्रियद्वारा सम्भवति। इदानीम् अस्माकं प्रत्यक्षमस्ति खलु, तद् एवं। इन्द्रियद्वारा सम्भवति तत् प्रत्यक्षम्। अयं घटः इति चाक्षुषज्ञानं। हम्म। योगसम्भवं चेत् योगेन सम्भवति। योगेन कथं सम्भवति? अस्माभिः योगः क्रियते। तमिळुभाषायां कुरुहैकावलप्पन् इति एकः आचार्यः आसीत्। हम्म। यामुनमुनेः आचार्यः, ओके। नाथमुनेः शिष्यः, यामुनमुनेः आचार्यः। नाथमुनेः पौत्रः अस्ति यामुनमुनिः। हम्म। नाथमुनिस् ग्राण्ड्सन् यामुनमुनिः। ओके। तस्य आळवन्धार् इति उच्यते, गीतार्थसङ्ग्रहस्य कर्ता। हाँ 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 हाँ, एवं। सिद्धित्रयं, गीतार्थसङ्ग्रहः, आगमप्रामाण्यम् इति तेषां ग्रन्थानां कर्ता अस्ति हाँ। यामुनमुनिः इति। यामुनमुनेः एकः आचार्यः, बहवः आचार्याः आसन्, तत्र एकः आचार्यः कुरुहैकावलप्पन् इति। अत्र इतः 150 किलोमीटर्स्, 150-200 किलोमीटर्स् भवति। ओ। गङ्गैकोण्ड 200 न भवति, 125 तथा भवति। एवं। गङ्गैकोण्डसोळपुरम् इति अस्ति। अच्छा। तमिळुभाषायां राजेन्द्रसोळः इति एकः राजा आसीत्। उपनमने राजेन्द्रसोळः इति आसीत्। तेन निर्मितः एकः आलयः, सूपर् भवति तत्र। तस्य पार्श्वे एव कुरुहैकावलप्पन् इति ग्रामः वर्तते। कुरुहैकावलप्पन् कोविल् इत्यपि उच्यते। तस्य आचार्यस्यैव नाम्ना सः ग्रामः इदानीमपि वर्तते। हम्म। तस्मिन्नेव पार्श्वे काटुमन्नार् इति वर्तते। तत्रैव यामुनमुनेः जन्मभूमि वर्तते। तत्र यः आसीत् कुरुहैकावलप्पन् इति, सः प्रतिदिनं योगेन कृष्णं साक्षात्कृतवान्। ओ। मुं विषयं यामुनमुनिः वदति पश्चात्, हाँ। पितामहं नाथ मुनिं विलोक्य इति। तत्र व्याख्यानकाराः लिखन्ति एवं। तत्र श्रीकृष्णं साक्षात्कृतवान् प्रतिदिनं योगेन। तथा इन्द्रियसम्भवं च इन्द्रियसम्भवं योगसम्भवं चेति इति प्रत्यक्षं द्विविधम्। इन्द्रियसम्भवं च बाह्यसम्भवम् आन्तरसम्भवं चेति द्विधा। हाँ। ओके। इन्द्रियेण जायमानं यत् प्रत्यक्षम् अस्ति तद् बाह्यसम्भवम् आन्तरसम्भवं चेति। बाह्यसम्भवं नाम चक्षुषा पश्यामि इत्युच्यते खलु।
तद् बाह्यसम्भवम्। आन्तरसम्भवं चेति मनसा पश्यामि इति उच्यते खलु। हम्म। बाह्येन्द्रियाणि विद्यमानसन्निकर्षयोग्य स्वविषयबोधजननानि इति न सर्वार्थसाक्षात्कारतन्निर्माण समर्थ पुरुषविशेषविषयबोधजननानि। बाह्येन्द्रियाणि बाह्येन्द्रियाणि ईश्वरं न साधयन्ति। बाह्येन्द्रियैः ईश्वरं द्रष्टुं शक्यते वा? न। हाँ। न शक्यते। मम हम्म। कर्मवशात् जायमानं यत् चक्षुः वर्तते, हाँ। तेन चक्षुषा ईश्वरं द्रष्टुं शक्नोमि वा? न शक। न शक्नुमः। न शक्नोमि। कुतः? यतोहि कर्मवशात् जायमानम् इदम् इन्द्रियम्। हाँ। अतः बाह्येन्द्रियाणि किं प्रदर्शयन्ति? विद्यमानसन्निकर्षवस्तूनि प्रदर्शयन्ति। एवं। इदमस्ति मम उपनेत्रम् अस्ति। मम उपनेत्रं चक्षुषा ज्ञायते। इदं मम उपनेत्रम् इति चक्षुषा ज्ञायते। एवं। अतः बाह्येन्द्रियं किं प्रदर्शयति? विद्यमानसन्निकर्षयोग्य स्वविषयबोधजननम्। सन्निकर्षः वर्तते वा? प्रत्यक्षग्रहणप्रकारः पूर्वमेव अस्माभिः दृष्टः। आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन ततः प्रत्यक्षमिति प्रत्यक्षग्रहणप्रकारः। अतः विद्यमानसन्निकर्षयोग्य स्वविषयबोधजननानि। किमर्थं तत्र योग्यपदं दत्तम्? अहमिदानीं हाल् मध्ये उपविशन् अस्मि। मम प्रकोष्ठे एकं वस्तु अस्ति। सन्निकर्षः वर्तते एव। अस्याः भित्तेः अपरस्मिन् पार्श्वे एकं वस्तु अस्ति। मया तद् द्रष्टुं शक्यते वा अधुना? न श- न शक्यते। कुतः? सन्निकर्षः अस्ति चेदपि योग्यं हाँ। नास्ति। एवं। द्रष्टुं न शक्यते। अतः सन्निकर्षयोग्य स्वविषयबोधजननानि बाह्येन्द्रियाणि। अतः न सर्वार्थ साक्षात्कार तन्निर्माण समर्थ पुरुष विशेष विषय बोध जननानि। सर्वात्कार सर्वार्थ साक्षात्कार तन्निर्माण समर्थः सा परमात्मा। अस्य जगतः कर्ता अस्ति सा परमात्मा। तं परमात्मानं बोधयितुं न शक्नुवन्ति बाह्येन्द्रियाणि इत्यर्थः। अतः न सर्वार्थ साक्षात्कार तन्निर्माण समर्थ पुरुष विशेष विषय बोध जननानि इति बाह्येन्द्रियाणि न ब्रह्म प्रतिपादयन्ति। नापि आन्तरम् आन्तरमपि न प्रतिपादयति। किमर्थं भो? बाह्येन्द्रियाणि न प्रतिपादयन्ति। अवगम्यते। आन्तरेन्द्रियाणि आन्तर इन्द्रियं किमर्थं न प्रतिपाद्यते इति सन्देहः जायते खलु। मनसा ध्यायामि इत्युच्यते। एवं मनसा पश्यामि इत्यपि भवतु नाम। इति चेत् तत्र उच्यते आन्तरसुखदुःखादिव्यतिरिक्त बहिर्विषयेषु तस्य बाह्येन्द्रिय अनपेक्ष प्रवृत्त्यनुभवत्तेः। बाह्येन्द्रियं विना मनसा ध्यायामि इत्युच्यते। मनसा पश्यामि इत्यपि प्रयोगः वर्तते। एवमस्ति खलु प्रयोगद्वयम्। एवं। एवं। एवमस्ति खलु। एवं। भवन्तः शक्यते चेत् वीडियो आन् कुर्वन्तु। चिन्ता नास्ति तत्र। वीडियो आफ् कर्तव्यमिति न। भवन्तं दृष्ट्वा पाठयितुम् इच्छामि। I want to see you always. नाप्यान्तरम् आन्तर इन्द्रियं न प्रतिपादयति। कुतः? प्रयोगद्वयं मया उक्तम् अधुना। मनसा ध्यायामि मनसा पश्यामि इति प्रयोगद्वयम्। इदानीं मनसा भगवन्तं श्रीमन्नारायणम् अहं पश्यामि, अथवा मनसा भगवन्तं श्रीमन्नारायणं ध्यायामि इति अहं वदामि। तत्र आन्तरसुखदुःखादि व्यतिरिक्त इदानीम् आन्तरसुखं मया ज्ञातुं शक्यते।
अथवा मनसि यत् दुःखं जायते, मनसि यत् सुखं जायते, तस्य अनुभवः मयि वर्तते। मया तावत् तत् ज्ञातुं शक्यते। इदानीं मम मनसि मम सुखमस्ति, सायङ्काले सम्यक् टिफन् भुक्तं मया, अतः मनसि सुखमस्ति। टिफन् एव न लब्धं सायङ्काले इति चेत् मनसि दुःखं जायते। अतः आन्तरसुखदुःखव्यतिरिक्त बहिर्विषयेषु बहिर्विषयेषु बाह्येन्द्रिय अपेक्षा वर्तते। तत्र भगवन्तम् अस्माकं मधुरान्तके विद्यमानं देवं श्रीरामचन्द्रमूर्तिम् अहं मनसा ध्यायामि। इदानीम् अहं ध्यायामि। अद्य आलयं प्रति न गतः अहं, तर्हि इदानीं मनसा ध्यायामि, सन्ध्याकाले मनसा ध्यायामि इति अहं वदामि। कथं मनसा ध्यायामि? प्रतिदिनम् अहं चक्षुषा पश्यन्नस्मि, अतः मनसा ध्यायामि अहम्। अद्य मनसा एव पश्यामि इति चिन्त्यताम्। अहम् एवम् उपविश्य मनसा पश्यन्नस्मि इति चिन्त्यताम्। तदा तदानीं सापि प्रतीतिः कथम् आगता? पूर्वं प्रत्यक्षेण चाक्षुषज्ञानेन अयम् अवकाशः लब्धः। श्रीरामचन्द्रमूर्तिं सम्यक् दृष्टवान् आसम् अहम्। अतः बाह्येन्द्रिय अनपेक्ष प्रवृत्तिः नो अनुभवते। प्र बाह्येन्द्रिय अपेक्षया एव प्रवृत्तिर्भवति। बाह्येन्द्रिय अनपेक्ष प्रवृत्तिस्तु न भवति, सत्यं न भवति। अतः आंतर सुख दुःखादि व्यतिरिक्त बहिर्विषयेषु नापि आंतरम्, आंतर सुख दुःखादि व्यतिरिक्त बहिर्विषयेषु तस्य बाह्येन्द्रिय अनपेक्ष प्रवृत्ति अनुभवते। अनेन किं ज्ञायते? बाह्येन्द्रियाणि न बोधजननानि, आंतर इंद्रियाणि बाह्येन्द्रियम् अनपेक्ष न प्रवर्तन्ते। बाह्येन्द्रियम् अपेक्षैव प्रवर्तन्ते। अतः इंद्रिय संभवं प्रत्यक्षम् ईश्वरं न साधयति। इंद्रिय संभव रूप प्रत्यक्षम् ईश्वरं न साधयति। अनन्तरं नापि योगजन्यम्, योगात् जायते इति योगजः, नापि योगजन्यमस्ति। योगेन अपि यो योग संभवं प्रत्यक्षमपि न ईश्वरं साधयति इति वक्तव्यम्। तत्र उच्यते भावना प्रकर्ष पर्यन्त जन्मनः तस्य विशदावभासत्वेपि पूर्वानुभूत विषय स्मृति मात्रत्वात् न प्रामाण्यमिति कुतः प्रत्यक्षता? तत्र उच्यते योगः कथं ज्ञायते? स्मरणात् ज्ञायते। का नाम स्मृतिः? पूर्वानुभवजन्य संस्कार मात्रजन्यं ज्ञानं स्मृतिः। योगं तु स्मरण भूतं वर्तते। स्मरणात् योगः इत्युच्यते। कथं? योगेन यद् ज्ञानं जायते तेन ज्ञानेन सर्वसाक्षात्कार तन्निर्माण सर्वार्थ साक्षात्कार तन्निर्माण समर्थ पुरुष विशेष विषय बोधः योगेन अपि न सिद्ध्यति। सामान्यतः योगः इत्युक्तौ योगेन यम नियम आसन प्राणायाम प्रत्याहार ध्यान धारण समाधि रूप योगेन सर्वसाक्षात्कार समर्थ ईश्वरः न सिद्ध्यति इत्युच्यते। कथं? तत्रापि भावना प्रकर्ष पर्यन्त जन्मनः पूर्वानुभवजन्य संस्कार मात्रजन्यं ज्ञानम्। पूर्वं यः विषयः अनुभूतः अस्माभिः तं विषयं पुनः पुनः पौनःपुन्येन मनसा ध्यायेत्
मया इदानीं मम 42 अस्ति। मम यदा 10 इयर्स् आसीत् तदानीम् एकः विषयः मया दृष्टः इति स्वीक्रियताम्। इदानीमपि तस्य विषयस्य स्मरणमस्ति। किमर्थं स्मरणमस्ति इत्युक्तौ भावना अस्ति, पुनः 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 संस्कारः वर्तते। एवं जातम् एवं जातम् एवं जातम् इति संस्कारः वर्तते। दशवर्षे मया सैकल् चालनसमये तदानीमेव on that time ever I have learnt cycle. मम तु क्लेशः सञ्जातः अत्र अस्ति। क्लेशः सञ्जातः अधः पतितवान् आसम् अहं मार्गे सैकल् अभ्याससमये पतितवान् आसम्। इदानीमपि वर्तते अत्र मम शरीरे सर्वत्रापि एवं रूपेण वेदना वर्तते एव। मार्क्स्, आक्सिडेण्ट् मार्क्स् सर्वत्रापि वर्तन्ते एव। बहु इदानीं भगवतः अनुग्रहात् इदानीं नास्ति, तावदेव वर्तते एव सर्वदा। अत्र अस्ति। इदानीं प्रतिदिनं यदा अहम् ऊर्ध्वपुण्ड्रं धरामि तदानीं तु अहं दर्पणे पश्यामि। दर्पणे यदा दृश्यते तदानीं स्मरणम् आगच्छति। इदानीं 32 इयर्स् 33 इयर्स् जातमस्ति तथापि मम स्मरणमस्ति कुत्र पतितवान् कथं पतितवान् इत्येवं रूपेण स्मरणमस्ति। कुतः? संस्कारः वर्तते, संस्कारः अस्ति। अतः भावना प्रकर्षपर्यन्त पूर्वं यः अनुभवः जातः तस्य अनुभवस्य विषये संस्कारः प्रतिदिनम् अस्ति इत्यतः तस्मिन् विषये मम भावना अस्ति। अतः भावना जन्मनः तस्य विशदावभासत्वेपि तेन कारणेन योगः अस्ति, योगः जायते। तस्य योग योगसम्भवरूपं प्रत्यक्षं विशदावभासत्वेपि। विशदावभासत्वं नाम समीचीनतया प्रकाशमानम् अस्ति चेदपि, प्रकाशमानम् अस्ति चेत् इदानीं समीचीनतया प्रकाशमानम् अस्ति। अत्र मम समीचीनतया प्रकाशमानम् अस्ति चेदपि पूर्वानुभूतविषयस्मृतिमात्रत्वात् पूर्वम् अस्मिन् विषये मम अनुभवः आसीत्। अयमेव विषयः इदानीं पुनः अपि स्मर्यते मया। अतः पूर्वानुभूतविषयस्मृतिमात्रत्वात् पूर्वं यः विषयः अनुभूतः तस्य विषये स्मृतिमात्रत्वात् न प्रामाण्यं। अतः स्मरणे प्रामाण्यमस्ति। योः प्रत्यक्षे पूर्वानुभवः एव तत्र प्रामाण्यमस्ति। कुतः प्रत्यक्षता? स्मरणं स्मरणं किम् उक्तं? स्मृतेः प्रत्यक्षे अन्तर्भावः इत्युक्तं। योगसम्भवरूपं प्रत्यक्षं किमस्ति अत्र? नास्ति एव। कुतः प्रत्यक्षता? तद् अतिरिक्तविषयत्वे कारणाभावात्। तद् अतिरिक्तविषयत्वं नाम पूर्वानुभवं विना यः कोऽपि विषयः अधुना अनुभूयते वा? यौहिकप्रत्यक्षेण। यौहिकप्रत्यक्षेण तथा अनुभवः नास्ति। इदानीं मीमांसकाः एवं वदन्ति, अस्माभिरपि चिन्त्यताम्। अस्माकं सिद्धान्ते तथा न, तथापि चिन्त्यताम्। अस्माभिः भगवत्प्रसादजन्यम् इत्यपि उच्यते। दिव्यं ददामि ते चक्षुः इति उक्तत्वात् एवं चिन्त्यताम्। इदानीं कुरुहैकावलप्पन् इत्युक्तं खलु, तस्य योगे योगावस्थायां श्रीकृष्णः प्रतिदिनम् आगतः इत्युक्तम्। एवं चिन्त्यताम्। श्रीकृष्णं पूर्वं कुरुहैकावलप्पः प्रत्यक्षेण दृष्टवान् स्यात्। अतः पूर्वानुभवजन्य स्मृतिमात्रजन्यं ज्ञानं स्मृतिः इति स्मरणं तत्र अस्ति। तद् अतिरिक्तविषयत्वे पूर्वानुभवं विना स्मरणं तु सर्वत्रापि नास्ति। कारणाभावात् कारणमेव नास्ति। तथा सति
तस्य भ्रमरूपता यत्किमपि तथा जायते इति स्वीक्रियताम् पूर्वानुभवं विना मम एतादृशः अनुभवः एव एतावत्पर्यन्तं नास्ति इति स्वीक्रियताम् प्रप्रथमवारम् अयं विषयः दृश्यते एतावत्पर्यन्तं सर्पमेव न दृष्टवान् अहम् प्रप्रथमवारं स्वप्ने सर्पमहं पश्यामि इति यः कोऽपि वदति इति स्वीक्रियताम् अस्माकं सिद्धान्ते न विशिष्टाद्वैतवेदान्ते इदानीं नोच्यते अयं दृष्टान्तः विशिष्टाद्वैतवेदान्ते नोच्यते विशिष्टाद्वैतवेदान्तं मिङ्गल् कृत्वा अमुं दृष्टान्तं मनसि नैव स्थापनीयमस्ति अयं दृष्टान्तः मनसि नैव स्थापनीयः एवं सामान्यतया चिन्त्यताम् सर्पमेव न दृष्टवान् आसमहं प्रप्रथमवारं स्वप्ने दृश्यते सर्पः यः यद्वस्तु मया स्वप्ने दृष्टं तद्वस्तु सर्पः इति वक्तुं शक्नोमि वा अहम् न कुतः सर्पस्य दर्शनमेव नास्ति मम एतावत्पर्यन्तं सर्पस्य अनुभवः एव नैव आगतः यदि सर्पविषये अनुभवः आगतश्चेत् मया स्वप्ने सर्पः दृष्टः इति वक्तुं शक्यते एवं अनुभवः नास्ति चेत् भ्रमरूपता तथा सति तस्य भ्रमरूपता एवं प्रत्यक्षं नास्ति इति प्रतिपादितम् नापि अनुमानम् इदानीं किं प्रमाणमिति किं तत्र प्रमाणमिति पृष्टं खलु प्रत्यक्षं नास्ति शास्त्रैकवेद्यत्वम् उक्तं खलु अतः प्रत्यक्षं नास्ति मीमांसकाः वदन्ति एतेषां खण्डनं तावत् नैयायिकाः वदन्त्येव प्रत्यक्षं नास्ति नापि अनुमानम् अनुमानं द्विविधं विशेषेण विशेषतः दृष्टम् अनुमानं सामान्यतः दृष्टम् अनुमानम् इति अनुमानस्य द्वैविध्यम् उच्यते अनुमानं द्विविधं विशेषतः दृष्टम् अनुमानम् एकं वस्तु उद्दिश्य अथवा एकं वस्तु सम्यक् दृष्ट्वा जायमानम् अनुमानं विशेषतः अनुमानं विशेषतः दृष्टम् अनुमानं सामान्यतः दृष्टम् अनुमानम् इत्युक्तौ प्रायः सर्वाण्यपि वस्तूनि समीचीनतया अवलोक्य तदा जायमानम् अनुमानं सामान्यतः अनुमानम् इदानीं सामान्यतः दृष्टं नाम पर्वतो वन्यमान् धूमात् यथा महानसः इति व्यवह्रियते भवन्तः जानन्त्येव अस्य अनुमानस्य अर्थः पक्षः पर्वतः अन्यथा नैव चिन्तनीयमस्ति अन्यैः अपि इदं दृश्यते इत्यतः किञ्चित् विवरणं कृत्वा वदामि भवन्तः अन्यथा नैव चिन्तयन्तु किमर्थमित्युक्तौ पर्वतो वन्यमान् धूमात् इत्यस्य सर्वस्यापि व्याख्यानं वदति इति नैव चिन्तनीयमस्ति एवं सामान्यतो दृष्टम् इति अनुमानस्य प्रयोगः ता इत्यत्र इदम् अनुमानं पर्वतो वन्यमान् दृष्टं पर्वतो वन्यमान् धूमात् यथा महानसः इति पर्वतः पक्षः वन्यमान् इति साध्यमस्ति वह्निः साध्यमस्ति वन्यमान् इति धूमादिति हेतुः महानसः इति दृष्टान्तः यत्र साध्यते स पक्षः यत् साध्यते तत् साध्यं येन साध्यते तद् हेतुः यथा साध्यते स दृष्टान्तः अतः पर्वतो वन्यमान् धूमात् यथा महानसः महानसे एका व्याप्तिः गृहीता का व्याप्तिः यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्तिः गृहीता यत्र वह्निरस्ति यत्र वह्निर्नास्ति तत्र धूमोऽपि नास्ति यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्तिः द्विविधा अन्वयव्याप्तिः व्यतिरेकव्याप्तिः इति उभयविधा व्याप्तिरपि तत्र गृहीता तां
व्याप्तिं गृहीत्वा अपरस्मिन् दिने एकस्मिन् पर्वते धूमः दृश्यते। धूमस्य दर्शनात् वह्निः अस्ति इति अनुमीयते। कथं? तया व्याप्त्या। यत्र यत्र धूमः तत्र तत्र वह्निः इति व्याप्त्या धूमदर्शनेन वह्निः अस्ति इति अनुमीयते। वह्निर्भवेत्, धूमस्य सत्त्वात् वह्निर्भवेत् इति अस्माभिः ऊह्यते। इदं सामान्यतो दृष्टम् अनुमानम्। विशेषतो दृष्टम् अनुमानम् इत्युक्तौ कृत्तिका इति एकं नक्षत्रमस्ति। अग्निर्न पातु कृत्तिकाः इति वेदमन्त्रः। कृत्तिका इति नक्षत्रमस्ति। कृत्तिका नक्षत्रस्य उदयानन्तरं रोहिणी नक्षत्रं जायते इति ज्ञायते। एवं क्रमेणैव नक्षत्राणि जायन्ते। अश्विनी, भरणी, कृत्तिका, रोहिणी इति। कृत्तिका नक्षत्र अनन्तरं रोहिणी नक्षत्रम् इत्युच्यते। कृत्तिका जाता एवम् अस्माकं चिन्तनमस्ति। कृत्तिकायाः उदयानन्तरं रोहिणी नक्षत्रस्य उदयः इति ज्ञानमस्ति। अनेन ज्ञानेन अस्माभिः किं चिन्त्यते, किम् अनुमानं भवति? कृत्तिका जाता, रोहिणी अपि जाता एव इति अनुमानं भवति। परं रोहिण्याः उदयं तावत् जननं, रोहिण्याः जननं तावत् अस्माभिः न ज्ञातं। कृत्तिकायाः जननमेव ज्ञातं। कृत्तिकायाः जननानन्तरं रोहिण्याः जननं भवति। कृत्तिकायाः जननं जातम् इति अस्माभिः ज्ञातं। तेन ज्ञानेन रोहिण्याः अपि जननं जाता स्यात्, जातं स्यात् इति अनुमानं भवति। अवगम्यते वा? इदं तावत् विशेषतः सृष्टम् अनुमानम् अस्ति। एवम् अनुमानस्य द्वैविध्यम् उक्तं। विशेषतः दृष्टम् अनुमानं, सामान्यतो दृष्टम् अनुमानम् इति अनुमानस्य द्वैविध्यम् अस्ति। अतीन्द्रियवस्तूनि सम्बन्ध अवधारण विरहात् न विशेषतः दृष्टम्। इदं वस्तु तावत् अतीन्द्रियवस्तु। ब्रह्म इति यद्वस्तु उक्तं तद्वस्तु इन्द्रियगोचरं न। अतीन्द्रियवस्तु, अतीन्द्रियवस्तु सम्बन्ध अवधारण विरहात् लोके अस्माभिः यानि यानि वस्तूनि दृश्यन्ते तेषां सर्वेषां वस्तूनां सम्बन्धः अस्माभिः अवगम्यते। लेखनी अस्ति, लेखन्याः प्रयोजनं किं? नोट् स्वीकृत्य लिखितुं शक्यते। कूपी अस्ति, कूप्याः प्रयोजनं किं? जलं पातुं शक्यते। लैपटॉप अस्ति, प्रयोजनं किं? पाठः पाठयितुं शक्यते। सम्बन्धः द्वयोः वस्तुनोः, अतः त्रयाणां वस्तूनां सम्बन्धः अस्माभिः ज्ञायते एव, स्पष्टं ज्ञायते। परम् अतीन्द्रियवस्तूनि सम्बन्ध अवधारण विरहात् जगतः कारणकर्ता परमात्मा इति विशेषतः दृष्ट अनुमानेन कथं ज्ञातुं शक्यते? अतः अत्यन्त बहुधा प्रकारेण इदं ज्ञातव्यम् इति कारणात् न विशेषतः दृष्टम् अनुमानम्। एकं निर्दिष्टं विषयं स्वीकृत्य इदं वक्तुं न शक्यते। कृत्तिका जननानन्तरं रोहिण्याः जननम् इति वक्तुं शक्यते तत्र। परं ब्रह्मणः जगत्कारणत्वं कथं वक्तुं शक्यते? ब्रह्मणः जगत्कारणत्वम् एकं विषयम् उद्दिश्य वक्तुं शक्यते वा? निर्दिश्यमानं विषयं वक्तुं शक्यते? निर्दिश्यमानं विषयम् उद्दिश्य वक्तुं शक्यते वा? न शक्यते। अतः बहुधा प्रकारेण वक्तव्यमस्ति। जगत्कारणत्वं ब्रह्म इति ज्ञातव्यं चेत्
आरम्भात् वक्तव्यमस्ति सर्वमपि। साक्षात् यः यज्ञोपवीतधारणं कृतवान् तत्र कृत्तिका नक्षत्र नक्षत्रमासीत्, अतः अद्य रोहिणी नक्षत्रं भवति इति अनुमानं कर्तुं शक्यते वा तदा? तत्र यथा अनुमानं भवति तथा अनुमानं तु अत्र न भवति। कुलालः घटं निर्मितवान्, कुलालः निमित्तकारणभूतः अस्ति, तथैव परमात्मा जगत् निर्मितवान्, परमात्मा निमित्तकारणभूतः अस्ति, एवं वक्तुं शक्यते वा? न शक्यते। समस्त वस्तु साक्षात्कार तन्निर्माण समर्थ पुरुष विशेष नियतम सामान्य दृष्टमपि लिंगम न उपलभ्यते। भोः, समर्थ वस्तु साक्षात्कार तन्निर्माण समर्थः परमात्मा जगत्कारणभूतः अस्ति। जगत्कारणभूतं परमात्मानं यथा पर्वतो वह्निमान् धूमात् यथा महानसः इत्यत्र सामान्यतया महानसे व्याप्तिं गृहीत्वा पर्वते धूमदर्शनेन वह्निः साध्यते, तथा साधयितुं न शक्यते। सामान्यतया साधयितुं न शक्यते। लिङ्गान्यपि नोपलभ्यन्ते, तादृश लिङ्गमेव नास्ति इति अनुमानेन, सामान्यतो दृष्टम् अनुमानेन, दृष्टेन अनुमानेन, विशेषतः दृष्टेन अनुमानेन उभयतापि ब्रह्म प्रतिपादयितुं न शक्यते। अतः प्रत्यक्षप्रमाणेन एवम् अनुमानप्रमाणेन द्वाभ्यां प्रमाणाभ्यां न संगच्छते ब्रह्मणः प्रामाण्यम् इत्युच्यते। श्वः पश्यामः, अद्य समापयामः। श्वः नैयायिकानां प्रश्नस्य आरम्भः, श्वः सायङ्काले पश्यामः। एवं, धन्यवादः। धन्यवादः। कवितार्किक सिंहाय कल्याण गुणसारिणे श्रीमते वेंकटेशाय वेदांत गुरवे नमः। धन्यवादः।